अस्य श्रीशनैश्चरकवचस्तोत्र महामंत्रस्य काश्यपऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृतपीडापरिहारार्थे जपे विनियोगः करन्यासः श्याम अंगुष्टाभ्याम नमः शीं तर्जनीभ्याम नमः शूं मध्यमाभ्याम नमः शैं अनामिकाभ्याम नमः शौं कनिष्ठिकाभ्याम नमः शः करतलकरपृष्ठाभ्याम नमः अंगन्यासः शां हृदयाय नमः शीं शिरसे स्वाहा शूं शिखायै वषट् शैं कवचाय हुं शौं नेत्रत्रयाय वौषट् शः अस्त्राय फट् भूर्भुवः सुवरूमिति दिग्बन्धः ध्यानम् चतुर्भुजं शनिं देवं चापतूणी कृपाणकं वरदं भीमदंष्ट्रं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलंकृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहम् मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमम् अथ कवचम् शनैश्चरशिरो रक्षे मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षे कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः फलश्रुतिः यहिदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इति श्रीपद्मपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ
अस्य श्रीशनैश्चरकवचस्तोत्र महामंत्रस्य काश्यपऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता। शं बीजं वां शक्तिः यं कीलकं मम शनैश्चरकृतपीडापरिहारार्थे जपे विनियोगः करन्यासः। श्याम अंगुष्टाभ्यां नमः। शीं तर्जनीभ्यां नमः। शूं मध्यमाभ्यां नमः। शैं अनामिकाभ्यां नमः। शौं कनिष्ठिकाभ्यां नमः। शः करतलकरपृष्ठाभ्यां नमः। अंगन्यासः। शां हृदयाय नमः। शीं शिरसि स्वाहा। शूं शिखायै वषट्। शैं कवचाय हुं। शौं नेत्रत्रयाय वौषट्। शः हस्त्राय फट्। भूर्भुवस्सुवरूमिति दिग्बन्धः। ध्यानम् चतुर्भुजं शनिं देवं चापतूणी कृपाणकं वरदं भीमदंष्ट्रं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलंकृतं ज्वालोर्ध्वमकुटाभासं नीलगृध्ररथावहम्। मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहारं नृणां ध्याये ग्रहगणोत्तमं। अथ कवचम् शनैश्चरशिरोरक्षे मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षे कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः। सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः फलश्रुतिः। यहिदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात्। इति श्रीपद्मपुराणे शनैश्चरकवचं सम्पूर्णम्।